देवी प्रपन्नार्थ हरे प्रसीद प्रसीद मातर्जगदखिलस्व प्रसीद विश्वेश्वरि पाहि विश्वं तमेश्वरि देवि चराचरस्व आधारभूता जगतस्तमेका महेश्वरूपेण तस्थितासि अपाङ्गस्वरूपस्थितया तैतदाह्वायति कृतस्तमलङ्गय वीर्यै तं वैष्णवी शक्तिरनन्तवीर्या विश्वेशवीयं परवासि माया सम्मोहीतं देवि समस्तमेतत् तं वै प्रसन्ना भूविमुक्तिहेतु विद्या समस्तास्तव देवि भेदा स्त्रीय समस्ता सकल जगत्सु त्वैकया पुरितमव्ययतत् का ते स्तुतिस्तव परापरोक्ति सर्वभूतायिदा देवी सर्गमुक्तिप्रदायिनी तं स्तुता स्तुत एका वा भवन्तु परमोक्तय सर्वस्वबुद्धिरूपेण जरस्य हृदि संस्थिते सर्गा परगर्ज देवी नारायणि नमस्तुते कालाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वेश परतौ शक्ते नारायणि नमस्तुते सर्वमङ्गल्यमङ्गल्ये शिवे सर्वार्थ साधिके स्वरण्ये त्र्यम्बके गौरी नारायणि नमस्तुते। सृष्टिस्थिति विनाशानं शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमस्तुते। शरणागत दीनार्थ परित्राणपरायणे सर्वस्वास्ति हरे देवी नारायणि नमस्तुते। हंसयुक्त विमानस्ते ब्रह्माण्डरूपधारिणी कौशाम्बक्षरिक देवी नारायणि नमस्तुते। त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरि स्वरूपेण नारायणि नमस्तुते। मयूरकुक्कुटवृत्ते महाशक्तिधरे नवे कौमानिरूपसंस्थाने नारायणि नमस्तुते। शङ्खचक्रगदाशार्गं गृहीतौ परमायुधे प्रसीद वैष्णविरूपे नारायणि नमस्तुते। गृहीतक्रमाचक्रे दणकौद्धतवसुन्धरे बहारूपिणि शिवे नारायणि नमस्तुते। नृसिंहरूपेण ग्रेण हन्तुं दैत्यान् कृतद्दमे त्रैलोक्यत्राणसहिते नारायणि नमस्तुते। किरीटिनि महावच्चे सहस्रनयनौज्ज्वले वृत्तप्राणहरे चन्द्री नारायणि नमस्तुते। शिवदूति स्वरूपेण हदरत्तमहावले घोररूपे महारावे नारायणि नमस्तुते। जगत्करालवदने शिरोमालाविभूषणे चामुण्डे मुण्डमथने नारायणि नमस्तुते। लक्ष्मी लज्जे महाविद्ये स्वस्यै पुष्टि स्वदे ध्रुवे महारात्रि महाविद्ये नारायणि नमस्तुते। मेघे सरस्वती भरे भूति बाभ्रवितामसि नियति तां प्रसीदेशे नारायणि नमस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभोस्त्राहि नो देवी दुर्गे देवी नमस्तुते। एतत्ते वदनं शम्मं लोचनश्च घोषितं पातूर सर्वभीतिभ्य कात्यायनि नमस्तुते। वालाकरालगुप्तग्रवाशेषासुरसूदनं त्रिशूलं पातूरभीतिर्भद्रकाली नमस्तुते। हीनस्ते दत्तते यांसि श्वेनापुर्या जगत् सा घण्टा पातु नो देवी पापेभ्यो सुतानिव। असुरसज्ञसापङ्कचरितस्तकरज्वला शुभाय खड्ग भवतु चण्डिके तां नता वयम्। रोगान् शेषान् पंसि तुष्ट्वा। दृष्ट्वा तु कामान् सकलान् अभीष्टान् तमाश्रितानागरविपन्नदानां तमाश्रिता ह्याश्रयातान् प्रयान्ति। एतत्कृत्वं एतत् कदनं च याद्धरवदीशां देवी महासूराणां रूपैरनकैर्बहुधाप्तमूर्तैः कृत्वाम्बिक तत् करोति कान्या। विद्यासु शास्त्रेषु विवेकदीपस्वाद्येषु वाक्येषु च कदन्या ममत्तगर्ते च महान्धकारे विद्धां यदतीयष्यम्। रक्षांसि यत्र गोवीशाञ्चनागा यत्रारयदस्युवलारि यत्र दावानवजत्र तथा विबद्धे तत्र स्थिता तन् परिपासि विश्वम्। विश्वेश्वरी त्वं परिपासि विश्वम्। विश्वात्तीकधारयसति विश्वम्। विश्वेषु वन्दा भवति भवन्ति विश्वाश्रय्यतै भक्तिनम्रा। देवी प्रसीद परिपालय नोर्व्रीकरत्तं यथा शूरवधादिनैव सद्य पापानि सर्वजगतां प्रशमागनयासु उत्पातपाकजनितांशमुपसर्गान् प्रणतानां प्रसीदतं देवी विश्वार्थहारिणी त्रैलोक्यवासिनि वाणिज्ये लोकानां वरदा भव।